वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। अवतारो हरेर्योऽयं कीर्तयेदन्वहं नरः सङ्कल्पास्तस्य सिद्ध्यन्ति स याति परमां गतिम्। ॐ नमो भगवते वासुदेवाय। श्रीमद्भागवत तृतीयस्कन्धः अथ द्वितीयोऽध्यायः। श्रीशुकोवाच इति भागवतः पृष्ठः क्षत्रावार्तां प्रियाश्रयां प्रतिवक्तुं न चोत्सेह औत्कण्ठ्यात् स्मारतेश्वरः। यः पञ्चहायनो मात्रा प्रातराशाय याचितः तन्नेच्छद्रचयन् यस्य सपर्यां बाललीलया स कथं सेवया तस्य कालेन जरसं पृष्ठो वार्तां प्रतिब्रूयाद् भर्तुः पादावनुस्मरन् समुहूर्तमभुस्तुष्णीं कृष्णाङ्घ्रिसुधया वृशं तीव्रेण भक्तियोगेन निमग्नः साधुनिवृतः पुलकोद्भिन्न सर्वाङ्गो मञ्चन्मीलदृशस्व च पूर्णार्थो लक्षितस्तेन स्नेहप्रसरसम्प्लुतः शनकैर्भगवान् लोकान् नृलोकं पुनरागतः विमृज्य नेत्रे विदुरं प्रत्याहोद्धवोत्स्मयन् उद्धववाच कृष्णद्यो मणिनिं लोचे गीर्णेष्वजगरेणः किं नुनः कुशलं ब्रूयां गतश्रीसुगृहेष्वहं दुर्भगोऽवत लोकोऽयं यदवो नितरामपि ये संवसन्तो न विदुर्हरिं मीना इवोडुपम् इङ्गितज्ञाः पुरप्रौढाः एकरामाश्च सात्वता मृषभं सर्वे भूता वा सममं सत देवस्य मायया स्पृष्टा ये चान्यदसदाश्रिताः भ्राम्यते धीर्न तद्वाक्यैरात्मन्युप्राप्मनोहरौ प्रदर्श्यात्तप्ततपसामवितृप्तदृशां नृणाम् आदायान्तर्धाद्यस्तु स्वबिम्बं लोकलोचनं यन्मर्त्यलीलोपैकं स्वयोगमायाबलं दर्शयता गृहीतं विस्मापनं स्वस्य च सौभगर्धे परं पदं भूषणभूषणाङ्गं यद्धर्मसूनोर्वतराजसूये निरीक्ष्य दृक्स्वस्तयनं त्रिलोकः कार्त्स्येन चाद्येह कथं विधातुरर्वाक्षतो कौशलमित्यमन्यत् यस्यानुरागप्लुतः सरासलीलावलोकप्रतिलब्धमाना व्रजस्त्रियो दृग्भिरनुप्रवृत्तधियोपतस्थो किल कृत्यशेषा शशान्तरूपैश्वतरैस्वरूपैरभ्यर्धमाने शुनकं पितात्मा परावरेशो महदंशयुक्तो युजोऽपि जातो भगवान् यथाग्निः मां खेदयत्येदजस्य जन्म विडम्बनं यद्वसुदेवगेहे ब्रजे च वासोर्भयादिवत् स्वयं पुराद्व्यवास्येद्यदनन्तवीर्यः धुनोति चेतस्मरतो ममेतद्यदाह पादाभिबन्धपित्रो ताताम्बकं साधुरशङ्कितानां प्रसीदतं नो कृतनिष्कृतीनां को वा अमस्याङ्ग्रसो जरेणो विस्मर्तुमीशीतपमान् विजिघ्नन् यो विस्फुरद्भ्रूविपटेन भूमिर्भारं कृतान्तेन तिरश्चकार दृष्ट्वा भवद्भिरनुराजसूये चैद्यश्च कृष्णं दुषतोऽपि सिद्धि यां योगिनः संस्पृह्यन्ति सम्यक् योगेन कस्त्वद्विरहं सहेत तथैव चान्ये नरलोकवीराय आह वे कृष्णमुखारविन्दं नेत्रे पिबन्तो नयनाभिरामं पार्थाश्रभूतः पदमापरस्य स्वयं त्वशाम्यातिशयस्त्रधीशः स्वाराज्यलक्ष्म्याप्तसमस्तकामः बलिं हरिद्भिश्चिरलोकपालै किरीटकोट्यैर्दपादपीठ तत्तस्य कैङ्कर्यमलं मृतान्नो विग्लापदत्यङ्गयदुग्रसेनं तिष्ठन्निषण्णं परमेष्टिधिष्ण्येन्यबोधयद्देव निधारयेति अहो बकीयं स्तनकालकूटं जिघांसयापाय यदप्यसाध्वी लेभे गतिं धातृ च तां ततोऽन्यं कं वा दयालुं शरणं व्रजेम मन्ये सुरान् भागवतांस्त्रधीशे संरम्भमार्गाभिनिविष्टचित्तान् ये संयुगे चक्षुरतार्क्ष्यपुत्रं हंसे सुनाभायुधपामवन्तन् वसुदेवस्य देवक्यां जातो भोजेन्द्रबन्धने चिकीर्षुर्भगवानस्य समजेनाभियाचितः ततो नन्दव्रजामितः पित्रा कंसाद्विविद्यता एकादशतमास्तत्र गुडार्ची सबलोपशत् परीतो वत्सभैर्वत्साचारयन् विहरद्विभूय मनोपवने कुजद्विज सङ्कलिताङ्घ्रिपे कौमारीं दर्शयश्चेष्टां प्रेक्षणीयां व्रजोकसामृतन्निवसन्मुग्धबाला सिंहावलोकनः य एव गोधनं लक्ष्म्यानिकेतं सुतगोवृषं चारयन्नगान् गोपान् रणद्वेणुतरीमवत् प्रयुक्तान् भोजराजेन मायिनः कामरूपिणः लीलया विनोदत्तास्तान् बालः क्रीडनकानिव विपन्नान् विषवानेन निगृह्य उत्थाप्यापायद्गावस्तत्त्वयं प्रकृतिस्ततम् अयाजयद्गोसवेन गोपराजं द्विजोत्तमे वित्तस्य चिरुभारस्य चिकीर्षन् सद्वयं विभुः वर्षतीन्द्रे वजः कोपाद्वग्नमानेति विवहल गोत्रलीलातपत्रेण त्रातो भद्रान् गृह्णता
शरच्छ शिखरैर्मिष्टं मानयन् रजनीमखं गायन् कल्पतं रेमे स्त्रीणां मण्डलमण्डनः। जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे विदुरोद्धवसंवादे द्वितीयोऽध्यायः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। अवतारो हरेर्योऽयं कीर्तयेदन्वहं नरः सङ्कल्पास्तस्य सिद्ध्यन्ति स याति परमां गतिम्। ओं नमो भगवते वासुदेवाय। अथ तृतीयोऽध्याय। उद्धवोवाच ततः स आगत्य पुरं स्वपित्रो चिकीर्षया संबलदेवसंयुतः निपातितुङ्गाद्रिपयूथनाथं हतं व्यकर्षत् व्यसुमोजसौर्व्यां सान्दीपने सत्कृत्प्रोक्तं ब्रह्मादित्यसविस्तरं तस्मै प्रातःवरं पुत्रं मृतं पञ्चजनोदरात् समाहुता भीष्मककन्याये श्रियः सवर्णेन बभूष येषां गान्धर्वभृत्यामशतां स्वभागं जह्ने पदं मूर्ध्नि दधत्सुपर्ण ककुदमतो विद्वनसोदमित्वा स्वयंवरेणाग्निजितीमवाह तद्भग्नमानानपिगृध्यतोऽज्ञाजघ्ने क्षतशस्त्रवृद्धस्वशस्त्रैः प्रियं प्रभुर्ग्राम्येव प्रियाया विदुस्रार्च्छत्तरं यदर्थे वज्रया द्रवतं सगुणोरशान्ध क्रीडामृगो नूनमयं वधूनां सुतं मृदेखं वपुषाग्रसन्तं दृष्ट्वा सुनाभोन्मथितं धरित्र्या आमन्त्रितस्वस्तेनयाय तेषं दत्त्वा तदन्तपुरमाविवेश तत्राहतास्ता नरदेवकन्याः कुजेन दृष्टा हरिमार्तबन्धम् उत्थाय सद्यो जगृह प्रवर्ष व्रीडानुरागप्रहितावलोके आसां मुहूर्त एकस्मिन्नानागारे श्रियोषतां संविदं जगृहे पाणिनरूपं समायया ताश्वपत्या न जनयाद् आत्मतुल्यानि सर्वतः एकैकस्यां दशदश प्रकृतिर्विभूषया कालमागतशालवादीननीकैरुन्धत परम् अजीघनस्त्वयं दिव्यं स्वपुंसां तेजादशत् शम्बरं द्विविधं बाणं मुरं बल्वलमेव च अन्यासदन्तवक्त्रादीन् वधीकांश्च घातयत्। अथ ते भ्रातृपुत्राणां पक्षेऽपततान् नृपान् चचालभू कुरुक्षेत्रं ये समापततां बलैः सकर्णदुःशासनसौ बलानां कुमन्त्रपाकेन यत् श्रियायुषं सुयोधनं सानुचरं श्रियानं भग्नोरुमर्व्याम्ननन्द पश्यन् कियान् भुवोऽयं क्षपितोरुभारो यद्रोणभीष्मार्जुनभीममूलै अष्टादशाक्षोहिणको मदंशै रास्ते बलं दुर्विषहं यदूनां यथो यदेषां भविता विवादो मध्वा मदाताम्रविलोचनानां नैषां मदोपाय इयातनोऽन्यो मय्यद्यतेऽन्तर्ददते स्वयं स्म एवं सञ्चन्ति भगवान् स्वराज्ये स्थाप्य धर्मजं नन्दयामास सुहृदः साधूनां वर्त्मदर्शयनोत्तरायां धृतपुरोर्वंशं साध्वमिहाभिमन्युना सभेद्रण्यस्त्रसंसन्य पुनर्भगवता धृतः अयाजयद्धर्मसुतम् अश्वमेधे स्त्रिभिर्विभु सोऽपीक्ष्मामनुजैरक्ष्मन् यते मे कृष्णमनव्रत भगवानपि विश्वात्मा लोकवेदपथानुग कामान् ससेव्य द्वावर्त्यामशक्तः साङ्ख्यमास्ततः स्निग्धस्मितावलोकेन वाचा पीयूषकल्मया चरित्रेणानवद्येन श्रीनिकेतेन चात्मना इमं लोकममुं चैव रमयन् सुतरां यदुन्रेमे क्षणदया दत्तक्षणस्त्रीक्षणसौरद तस्यैव रममाणस्य संवत्सरगणान् बहून् गृहमेधेषु योगेषु विरागः समजायत दैवाधीनेषु कामेषु दैवाधीनः स्वयं पमान् किं विश्रमेत योगेन योगेश्वरमनुव्रतः पुर्यां कदाचित् क्रीडद्भिर्यदुभोजकुमारकैः कोपिता मुनयः श्रीपुरभगवन्मत्तकोविदा ततः कतिपये रमाशिर्विष्णुभोजान्धकादयः ययुप्रवासं संनष्टा रथैर्देवविमोहिताः तत्र स्नात्वा पितॄन् देवान् ऋषीश्चैव तदम्बसा तर्पयित्वादविप्रेभ्यो गावो बहुगुणाय तदु हिरण्यं रजतं शय्यां वाशांस्य जनकम्बलान् यानं रथानवान् कन्याधरां मृत्युकरीमपि अन्नं चौरुरसं तेभ्यो दत्त्वा भगवदर्पणं गोविप्रार्था स्वसूरा प्रणेमुर्भुविमूर्धवि। जय जय श्रीमद्भागवते महापुराणे पारमहंस्यसंहितायां तृतीयस्कन्धे विदुरोद्धवसंवादे तृतीयोऽध्यायः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। अवतारो हरेर्योऽयं कीर्तयेदन्वहं नरः सङ्कल्पास्तस्य सिद्ध्यन्ति स याति परमां गतिम्। ओं नमो भगवते वासुदेवाय। चतुर्थोऽध्यायोवाच अथ ते तदनुज्ञाता भक्त्वा पीत्वा च वारुणीं तया बिभ्रंशतज्ञानादरुक्तेर्मम तेषां मेरे यदोषेण विषमीकृतचेतसां निम्लोचतिरभावासीद् वेणुना विमर्दनं भगवान् स्वात्ममाया गतं तामवलोक्य स सरस्वतीमुपस्पृश्य वृक्षमूलमुपाविशत्। अहं चोक्तो भगवता प्रपन्नार्ति हरेण च बदरीं तं प्रयाहीति स्वकुलं सञ्जीर्षुणा अथापि तदभिप्रेतं जानन्नः वृन्दम पृष्ठतुन्नगमं भर्तुपादविश्लेषणाक्षम अधराक्षमेकमासीनं विचन्वन्दयितं पतिं श्रीनिकेतं सरस्वत्यां कृतकेतमकेतनं श्यामावदातं विरजं प्रशान्तारुणलोचनं द्योर्भीष्टदुर्विविदतं पीतकोशाम्बरेण च वाम उरावधिश्रित्य दक्षिणाङ्ग्रिसरोहम् अपाश्रतार्वकास्वत्थ
अकृशं त्यक्तविफलं तस्मिन् महाभागवतो द्वैपायन सहस्रकालोकानुचरन् सद्य आससादयदृक्षया तस्यानुरक्तस्य मुनिर्मुकुन्द प्रमोदभावानतकन्दरस्य शृण्वतो मामनुरागः स समीक्षये विश्रमयान्नुवाच श्रीभगवानुवाच वेदाहमन्तरमनभिषीप्सितं ते ददामि यत्तद्रवापमन्ये शस्त्रे पुराविष्टसजां वसूना मत्सद्यकामेन वसुत्वेष्ट स एष साधो चरमो भवानामासादितस्ते मदग्रहो यत् यन्मां लोकां रहयोत्सृजन्तं दृष्ट्या तदेशान् विशदानुवृत्त्या पुरा मया प्रोक्तमजायनाभ्ये पद्मे निषण्णाय ममादिसर्गे ज्ञानं परं मन्महिमाभासं यत्सूरयो भागवतं वदन्ति इत्यादितोक्तपरमस्य पुंसप्रतिक्षणानुग्रहभाजनोऽहं स्नेहोत्तरो मा स्खलिताक्षरस्थं मम मंचस्य च प्राञ्जलिरावभासे को नीशते पादसरोजभाजां सुदुर्लभोर्तेषु चतुर्षुभिः तथा विनाहं प्रवीणो मे भूमन् भवत्पदाम्भोजनिषेवणोत्सुक कर्माण्यनीहस्य भवो भवस्य दुर्गाश्रयोधारिभयात् पलायनं कालात्मनो यत्प्रमदायताश्रयस्यान्मरते खिद्यति धीर्विदाम्यः मन्त्रेषु मां वापहूयत्यं नकुण्ठताखण्डसदात्मबोध पृच्छे प्रभवमुग्धैवा प्रमत्तस्तन्नो मनो मोहयतीव देव ज्ञानं परं स्वात्मरः प्रकाशं प्रोवाच कस्मै भगवान् समग्रम् अभिक्षमं नो गृहणाय भरतवरदाञ्जसा यद्व्रजनं तरेम इत्याविदितहार्दाय मह्यं स भगवान् परः आदिदेशारविन्दाक्षात्मनः परमांसतिं स एवमाराधितपादतीर्थादधीततत्त्वात्मविबोधमार्ग प्रणम्य पादौ परिवृत्य देवं यहागतोऽयं विरहातुरात्मा स्वयं तद्दर्शनाह्लादवियोगार्थे यतः प्रभो गमिष्येदं तस्य अवदर्याश्रममण्डलं यत्र नारायणो देवो नरश्च भगवान् ऋषिमृतं तीव्रं तपो दीर्घं ते पाते लोकभावनौ श्रीशुकवाच इत्युद्धवादुपाकर्ण्य श्रदां दुस्सहं वधं ज्ञानेन यच्छक्ना शोकमत्पतितं वधः सतं महाभागवतं व्रजन्तं घोरवर्षभ विश्रम्भादभ्यदत्तेदं मुख्यं कृष्णपरिग्रहे श्रीविदुर्वाच ज्ञानं परमस्वात्मरः प्रकाशं यदाह योगेश्वर ईश्वरस्ते वक्तुं भवान्नो रतिरिध्ये विष्णोर्मृत्या स्वभृत्या कृतश्चरन्ति युद्धवाच ननुते तत्त्वसंग्राध्य ऋषिघोषारवन्ति मे साक्षात् भगवतादिष्टो मर्त्यलोकं जिहासता श्रीशुकवाच इति सह विदूरेण विश्वमूर्तिर्गुणकथया स्वधया प्लावितो ऋतापः क्षणमिव पुलिनेयमश्वसुस्तां समुषित औपगविर्विनिशां ततो गात् राजोवाच निधनमुपगतेषु वृष्णिभोजे स्वधिरथयूथपयूथपेषु मुख्यः स तु कथमवशिष्ट उद्धवो यद्हरिरपि तत्यज आकृतिं त्रधीशः श्रीशुकवाच ब्रह्मशापापदेशेन कालेनामोघवाञ्छतः संहृत्य शुक्लं नूनं त्यक्षन् देहमचिन्तयत् अस्माल्लोकादुपरते मयि ज्ञानं मदाश्रयम् अर्हत्यद्भवेवाद्धः सम्प्रत्यात्मवताम्बरः नोद्धवोऽन्यपो मन्यूनो यद्गुणैनार्दतः प्रभुः अतो मद्वयनं लोकं गाहयन्निवतिष्ठतु एवं त्रिलोकगुरुणा सन्दुष्टः शब्दयो निनाबदर्याश्रमासाद्य हरिमीजे समाधिना विदुरोऽप्यद्धवात् श्रुत्वा कृष्णस्य परमात्मनः क्रीडयोत्पात्यदेहस्य कर्माणि श्लाघितानि च देहन्यासं च तस्यैवं धीराणां धैर्यवर्धनम् अन्येषां दुष्करतरं पशूनां विक्लवात्मनाम् आत्मानं च गुरुश्रेष्ठकृष्णेन मनसे क्षतं ध्यायन् गते भागवते रुरोधप्रेमविफल कालिन्द्याः कतिविशुद्ध अहोभिर्भरतर्षभ प्रापद्यत स्वसरितं यत्र मित्रासतो मुनि जय श्रीमद्भागवते महापुराणे पारमहंससंहितायां तृतीयस्कन्धे विदुरोद्धवसंवादे चतुर्थोऽध्यायः कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः अवतारो हरेर्योऽयं कीर्तयेदन्नहं नरः संकल्पास्तस्य सिद्ध्यन्ति स याति परमां गतिम् ओं नमो भगवते वासुदेवाय पञ्चमोऽध्याय श्रीशुकवाच द्वारीदुनद्या ऋषभः कुरूणां मैत्रेयमासीनमगाधबोधं शैत्योपसृत्या च तभावशुद्धपप्रच्छ सौशील्यगुणाभितृप्ता विदुर्वाच सुखाय कर्माणि करोति लोको न ते सुखं वान्यदुपारं वा विन्देत भूयस्तव एव दुःखं यदत्र युक्तं भगवान् वदिन्न जनस्य कृष्णाद्विमुखस्य देवादधर्मशीलस्य सदुःखितस्य अनुग्रहायेह चरन्ति नूनं भूतानि भव्यानि जनार्दनस्य तत्साधुवर्यादिशवर्त्मसन्नः संग्राधितो भगवान् येन पुंसां हृदिस्ततो यच्छति भक्तिभूते ज्ञानं सतत्वाधिगमं पुराणं करोति कर्माणि कृतावतारो यान्यात्मतन्त्र भगवान् श्रधीश यदा ससर्जाग्रतं निरीह संस्थाप्य वृत्तिं जगतो विदत्ते यथा पुनः स्वेकैतं निवेश्य सेते गुहायां सनिवृत्तवृत्ति योगेश्वराधीश्वर एक एव धनुप्रविष्टो बहुधा यथासीत् क्रीडन् विदत्ते द्विजुगोऽसुराणां क्षेमाय कर्माण्यवतारभेदे मनो न तृप्यत्य विषण्णुतां न श्लोकमौले श्रितामृतानि ये स्वत्वभेदेरतिलोकनाथो लोकान् लोकान् सलोकपालान् अचीकृपद्यत्र हि सर्वतत्त्वनिकायभेदोऽधिकृतप्रतीत येन प्रजानामुतमात्मकर्म रूपाभिधानां च विधां विदत्त्व नारायणो विश्वसृडात्मयोनिरेतच्चनो वर्णय विप्रवर्य परावरेषां भगवन्व्रतानि श्रुतानि मे व्यासमुखादवीक्षणम् अतृप्तमक्षुल्लसुखावहानां तेषां मृते कृष्णकथामृतौघात्
गस्तु प्रैतीर्थपदो विधानास्तत्रेषुभः सूर्यभिरीड्यमानात् यः कर्णनाडिं पुरुषस्यायो भवप्रदां गेहरतिं झनक्ति मुनिर्विवक्षुर्भगवद्गुणानां सखापिते भारतमाह कृष्ण यस्मिन् नृणां ग्राम्यसुखानुवादे मतिर्गृहीतानुहरे कथायां सा श्रद्दधानस्य विवर्धमाना विरक्तिमन्यत्र करोति पुंसः हरे पदानुस्मृतिनिवृतस्य समसदुःखातिस्य मासुधत्ते तस्योच्च शोच्छानवदोचनोचे हरे कथायां व्यवघानघैन क्षणोति देवो निमिषस्तु येषामायुर्वधावादिति स्मृतीनां तदस्य कौशारवशर्मदा तु हरे कथामेव कथासुसारमुद्धृत्य वस्वेभ्यवार्धबन्धशिवाय नः कीर्तय तीर्थकीर्ते स विश्वजन्मास्तिसंयमार्थे कृतावतारः प्रगृहीतशक्ति चकारकर्माण्यपि पुरुषाणि यानीश्वरः कीर्तयतानि मह्यम् श्रीशुकवाच स एवं भगवान् पृष्टः क्षत्राकौशारविर्मुनिपुंसानिःश्रेयसार्थेन तमाह बहुमानयत् श्रीमैत्रेयवाच साधु पृष्ठं त्वया साधु लोकान् साधुनो गृह्णता कीर्तिं वतन्नता लोके आत्मनो दोक्षजात्मनः नैतच्छत्रं त्वयि छत्रबादरायण वीर्यजे गृहीतोऽन्यभावेन यत्त्वया शरीरीश्वर माण्डव्यशापात् भगवान् प्रजासंयमनोयमः भ्रातृक्षेत्रे भजिष्यायां जातः सत्यवती सुतात् भवान् न भगवतो नित्यं सस्मतः सानुगस्य च यस्य ज्ञानोपदेशाय मादशद्भगवान् व्रजन् अथ ते भगवल्लीला योगमायोपबृंहता विश्वस्तत्त्वपदान्तार्थवर्णयामि पूर्वश भगवानेका आसीदमग्र आत्मात्मनां विभुः आत्मेच्छानुगतावात्मानानामत्युपलक्षणः स वा एष तदा दृष्ट्वा नापश्य दृश्यमेकरात्मेने सन्तमेवात्मानं सप्तशक्तिरसप्तदिक् सा वा एतशदृष्टशक्तिः स सदात्मका माया नाम महाभागयेदं निर्ममे विभुः कालवृत्त्या तु मायायां गुणमय्यामदोक्षजः पुरुषेणात्मभूतेन वीर्यमादत्त वीर्यवान् ततो भवन्महातत्त्वमव्यक्ता कालचोदिता विज्ञानात्मात्मदेहस्त्वं विश्वं व्यञ्जस्तमोनुदः सोऽप्यं सगुणकालात्मा भगवद्दृष्टिगोचर आत्मानं विक्रोधात्मा विश्वस्य स्वशिक्षया महत्तत्वात् बकुर्वाणादहन्तत्वविजायतः कार्यकारणकर्तात्मा भूतेन्द्रियमनोमयः वैकारिकस्तेजसश्च तामसश्चेत्यहं द्रुधा अहं तत्त्वात् बकुर्वाणान् मनोवैकारकादभूत् वैकारकाश्रियदेवार्थाव्यञ्जनं यतः तैजसानेन्द्रियाण्येव ज्ञानकर्ममयानि च तामसो भूतसूक्ष्मादरीतखं लिङ्गमात्मनः कालमायांसयोगेन भगवद्वीक्षितं नवः नवसो न शतं स्पर्शं विकुर्वन्निर्ममे निलम् अनिलोऽपि विकुर्वाणो नवसोरुबलान्वितः ससर्जरूपतन्मात्रं ज्योतिर्लोकस्य लोचनम् आनिलेनान्वितं ज्योतिर्विकुर्वत्परवीक्षितम् आधत्ताम्बूरसमयं कालमायांसयोगतः ज्योतिषाम्बोनसंसृष्ट विकुर्वद्ब्रह्मवीक्षितं महिं गन्धगुणामाधात् कालमायांसयोगतः भूतानां नवादीनां यद्यद्भव्यावरावरं तेषां परानुसंसर्गात् यथासङ्ख्यं गुणान् विदुः एते देवकला विष्णुकालमायांसलिङ्गिनः नानात्वात् सत्क्रियानीशा प्रोचो प्राञ्जलयोऽपि मुं देवावचो नमामते देवपदारविन्दं प्रपन्नतापोपशमातपत्रं यन्मूलकेता यतोऽञ्जसोरुचंसारदुःखं भैरुक्षपन्ति धातर्यदस्मिन् भवैष जीवास्तापत्रयेणोपहता न शर्म आत्मल्लभन्ते भगवंस्तवाङ्ग्रेच्छायां सविद्यामताश्रयेम मार्गन्धीयत्ते मुखपद्मनीडे छन्दसपर्णे ऋषयो विविक्ते यस्यागमर्षोदरसद्विराया पदं पदं तीर्थपदप्रपन्ना यस्रद्वया श्रुतवत्या च भक्त्या संसृज्यमाने हृदयवधाय ज्ञानेन वैराग्यबलेन धीरा व्रजेम तथेङ्घ्रिसरोजपीठं विश्वस्य जन्मस्थितिसंयमार्थे कृतावतारस्य पदां भजं ते व्रजेम सर्वे शरणं यदि सस्मृतं प्रयच्छत्य वयं स्वपुंसां यत्सानुबन्धे सति देहगेहे मृत्युडुराग्रहाणां पुंसां सुदूरं वसतोऽपि पर्यां भजेम तत्ते भगवन्पदाब्जं तान् वेयसद्वृत्तिविरक्षवीर्ये पराहतान्तर्मनस परेश अथो न पश्यन्तुर्गाय नूनं ये ते पदान्यासविलासलक्ष्म्या पानेन ते देवकथा सुधाया प्रविद्य भक्त्या विशदाशया ये वैराग्यसारं प्रतिलभ्य बोधं यथाञ्जसान्वेयुरकुण्ठधिष्ण्यं तथा परे चात्मसमाधियोगबलेन जत्वा प्रकृतिं बलिष्ठां त्वामेव धीरा पुरुषं वसन्ति तेषां श्रमस्यान्न तु सेवयाते तत्ते वयं लोकस्य शिक्षया च त्वया न सृष्टा श्रीवरात्मविश्व सर्वे वियुक्ता स्वविहारतन्त्र न शक्नमस्तत्प्रतिहर्तवेदे यावद्बलिं तेजहरामकाले यथा वयं चान्नवदाम यत्र यतो वयेषां तैमे हि लोका बलिं हरन्त्योन्यवदन्त्यनुहा त्वं न सुराणामसि सान्वयानां कूटस्थ आद्य पुरुषपुराण त्वं देवशक्त्यां गुणकर्मयो नो रेतस्त्वजायां गविमाददिग्य ततो वयं सत्प्रमुखायर्थे बहुविमात्मन् कर्वाम किं ते त्वं न सचक्षु परदेहि शक्त्या देवक्रियार्थे यदनुग्रहाणां श्रीमद्भागवते महापुराणे पारमसंहितायां तृतीयस्कन्धे पञ्चमोऽध्यायः श्रीराधाकृष्णचरणार्पणमस्तु कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः अवतारो हरेर्योऽयं कीर्तयेदन्वहं नरः सङ्कल्पास्तस्य सद्यन्ति स याति परमां गतिम् ॐ नमो भगवते वासुदेवाय
अथ षष्ठोऽध्याय ऋषिरुवाच तितासां स्वशक्तीनां सतीनामशते वेत्य स प्रसुप्तलोकतन्त्राणां निशाम्य गतिरीश्वरकालसंज्ञा तदा देवीं विप्रशक्तिमनुक्रमः त्रयोविंशतितत्त्वानां गणं युगपदाविशत् सोनुप्रविष्टो भगवान् श्रेष्ठारूपेण तं गणं भिन्नं संयोजयामास तत्त्वं कर्म प्रबोधयन् प्रबुद्धकर्मा देवेन त्रयोविंशतिको गणः प्रेरितो जनयस्त्वाभिर्मात्राभिरतिपूरुषं परेण विशदा स्वस्मिन् मात्रया विश्वषड्गणः चक्षुभान्योन्यमासादि यस्मिन् लोकाश्राजरा हिरण्मयः स पुरुषसहस्रपरिवत्सरान् आण्डकोशवासाप्सु सर्वसत्त्वोपबृंहत सवै विश्वसजां गर्भो देवकर्मात्मशक्तिमान् विभाजात्मनात्मानमेकदा दशदा त्रिधा एष विशेषसत्त्वानाम् आत्मां स परमात्मनाद्योऽवतारो यत्रासौ भूतग्रामविभाव्यते साध्यात्मः साधिदैवस्य साधिभूत इति त्रिधा विराट् प्राणो दशवद एकदा हृदयेन च स्मरन् विश्वसजामेश्व विज्ञापितमधोक्षजः विराज मतवत्स्वेन तेजशेषां विवृत्तये अथ तस्याभितप्तस्य गतिचायतनानिह निरपद्यन्ते देवानां तानि मे गतदशृणु तस्याग्नराष्ट्रं निर्भिन्नं लोकपालो वशत्पदं वाचा स्वांसेन वक्तव्यं ययासो प्रतिपद्यते निर्भिन्नं तालवर्णो लोकपालो विशद्भरे जिह्वांसेन चरस ययासो प्रतिपद्यते निर्भिन्यश्विनो नासो विष्णोर्विशतां पदां घ्राणेनांसेन गन्धस्य प्रतिर्पत्र्यतो भवेत् निर्भिन्यक्षिणी त्वष्टा लोकपालो विशद्बभो चक्षुषांसेन रूपाणां प्रत्यर्पतेतो भवेत् निर्भिन्नान्यस्य चरमाणि लोकपालो निलो विशत् प्राणेनांशेन संस्पर्श येनासो प्रतिपद्यते कर्णावश्य विनिर्भिन्नो दक्षिणं स्वं विविश्वरदशः श्रोत्रेणांशेन शब्दस्य शुद्धिं येन प्रपद्यते त्वचमस्य विनिर्भिन्यां विविश्वरदक्षिणमौषधि अंशेन रोमभिखण्डं येरसो प्रतिपद्यते मेढ्रं दस्य विनिर्भिन्नं स्वदिष्णं कपाविशत्रेतसांसेन येनासावानन्दं प्रतिपद्यते गदं पुंसो विनिर्भिन्नं मित्रो लोकेशाविशद्वायुनांसेन येनाशो विसर्गं प्रतिपद्यते हस्तावश्य विनिर्भिन्नावन्द्रस्वर्पतिराविशद् वार्तयांसेन पुरुषो यया प्रत्यं प्रपद्यते पादावश्य विनिर्भिन्नो लोकेश विष्णुराविशद् गत्या स्वांसेन पुरुषो यया प्राप्यं प्रपद्यते बुद्धिं चाश विनिर्भिन्नां वागीशोदिष्णमाविशद् बोधेनांसेन बोधव्य प्रतिपत्तरितो भवेत् हृदयं चाश निर्भिन्नं चन्द्रमादिष्णमा विशतमनसांसेन येनासो विक्रियां प्रतिपद्यते आत्मानं चाश निर्भिन्नम् अभिमानो विशत्पदं कर्मणांसेन येनासो कर्तव्यं प्रतिपद्यते सत्त्वं चाश विनिर्भिन्नं महाविष्णुमुपाविशच्चित्तेनांसेन येनासो विज्ञानं प्रतिपद्यते शीष्णोस्य दोर्धरापद्भ्यां खम्नाभिरपद्यत गुणानां मृत्यो येषु प्रतीयन्ते सुरादयः आत्यन्तिकेन सत्त्वेन दिवं देवा प्रपेदिरे धरां रजस्वभावेन प्रणयो ये चताननु तार्तीयेन स्वभावेन भगवान्नाभिमाश्रिता विभोरन्तरं व्योमये रुद्रपार्षदां गणः मखतो वर्तत ब्रह्म पुरुषस्य कुरुद्वः यस्तो न मुखत्वद्वर्णानां मुख्यो भूद्ब्राह्मणो गुरुः बाहाभ्यो वर्तते क्षत्रं क्षत्रियस्तदनुव्रत यो जातस्त्रायते वर्णान् पौरुषः कण्टकक्षणात् विशो वर्तन्त तस्यो विर्लोकवृत्तिकरी विभो वैश्यस्तदुद्धभो वार्तां नृणां यः समवर्तयत् पद्भ्यां भगवतो यज्ञे शुश्रूषा धर्मसिद्धये तस्यां जातपराशूद्र यद्वृत्त्या तुष्यते हरिः एते वर्णाः स्वधर्मेण यजन्ति स्वगुरुं हरिं श्रद्धयात्मप्रसिद्ध्यर्थं यज्जातः स पृथिवी एतक्षत्रभगवतो देवकर्मात्मरूपिणः कश्रद्धयादुपाकर्तुं योगमाया बलोदयम् अथापि कीर्तयाम्यं यथामति यथा श्रुतं कीर्तिं हरे स्वां सत्कर्तुं गिरमन्याभिधासतुम् एकान्तलाभं वचसो न पुंसां श्लोकमौलिर्गुणपादमाहो सतेश्च विद्वद्भिरूपाकृतायां कथासधायामुपसंप्रयोगम् आत्मनोपसतो वत्स महिमा कविनादिना संवत्सरसहस्रान्ते धिया योगविपक्वया अतो भगवतो माया मायिनामपि मोहिनी यस्त्वयं चात्मसर्वात्मा न वेद किमुतापुरे यतो प्राप्य न वर्तन्त वाचश्च मनसा सह अहं चान्यदेवास्तस्मै भगवते नमः श्रीमद्भागवते महापुराणे पारमहंससंहितायां तृतीयस्कन्धे षष्ठोऽध्यायः श्रीराधाकृष्णचरणार्पणमस्तु। कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। अवतारो हरेर्योऽयं कीर्तयेदन्वहं नरः संकल्पास्तस्य सिद्ध्यन्ति स याति परमां गतिम्। ओं नमो भगवते वासुदेवाय। सप्तमोऽध्यायः श्रीशुकवाच एवं प्रमाणं मैत्रेयं द्वैपायन सुतोबुधः प्रीडयन् व्यभारत्य विदुरः प्रत्यभाषत विदुर्वाच ब्रह्मन् कथं भगवतश्चन्मात्रस्य विकारणः लीलया चापि युज्येर निर्गुणस्य गुणाक्रियाः क्रीडया मध्यमोर्वश्य कामस्य क्रीडयशतान्यथा स्वतस्तृप्तस्य स कथं निवृतस्य सदान्यतः अस्त्राक्षित् भगवान् विश्वं गुणमय्यात्ममायया तया संस्थापयेत् तच्चद्भूयः प्रत्यभिधास्यति देशतः कालतो योषावस्थातः स्वतोन्नतः अविलुप्तावबोधात्मा स यज्ञेता जया कथं भगवानेक एवेष सर्वक्षेत्रेषु अवस्थितः अमुष्यदुर्गवस्त्वं वा क्लेशो वा कर्मभिकुतः एतस्मिन् मे मनोविद्वान् खद्यते ज्ञानसङ्कटे तन्नः प्राणदविभो कश्मलं मानसं महत्। श्रीशुकवाच सैत्थं ज्योतितः क्षत्रा तत्त्वजिज्ञासना पुनः प्रत्या भगवच्चित्तः स्मे अन्यमगतस्मेह। मैत्रेयोवाच
संयं भगवतो माया यन्नयेन विरुध्यते ईश्वरस्य विमुक्तस्य कार्पण्यमतबन्धनं यदर्थेन विनामस्य पुंसात्मविपर्य प्रतीयत उपदृष्ट स्वसरच्छेदनादिकः यथा जले चन्द्रमसः कम्पादिस्तत्कृतो गुणः दृश्यते सन्नपि दृष्टरात्मनो नात्मनो गुणः सविनिवृत्तधर्मेण वासुदेवानुकम्पया भगवद्भक्तियोगेन तरोधत्ते शनैरिह यदेन्द्रियो परामोथ दृष्ट्वात्मनि परो हरो विरीयन्ते तदा क्लेशः संसुप्तस्यैव कृत्स्नस अशेषसङ्क्लेशसमं विधत्ते गुणानुवादश्रवणं मुरारे कुतः पुनस्तच्चरणारविन्दपरागसेवारतिरात्मलब्ध्वा विद्रोवाच सञ्छिन्नसंशयो मह्यं तव सूक्तासनाभिहो भयत्राभिभुवन्मनो मे सम्प्रधापति तद्वै तद्व्रतं बध्वन् आत्ममायानं हरे आभात्यपार्थं निर्मूलं विश्वमूलं च यद्वहि यस्य मूढतमो लोके यस्य बुद्धिः परं गतः तावभूसकमेदत्य क्लिश्यतन्त्रतोर्जनः अर्थाभावं विनिश्चित्य प्रतिदस्यापि नात्मनः तां चापि युष्मच्चरणसेवयाहं प्राणदे यत्सेवया भगवतः कूटस्थस्य मदद्विषः रतिवासो भवेत् तीव्रपादयोर्व्यसनार्दनः दुरापायल्पतवसा सेवा वैकुण्ठपर्मसो यत्रोपगीयते नित्यं देवदेवो जनार्दनः षष्ट्वाग्रे महदादिनी सविकारण्यनुक्रमा तेभ्यो विराजमुद्धृत्य तमनुप्राविशद्विभुः यमाहुराद्यं पुरुषं सहस्राङ्गृपवाहुकं यत्र विश्वमे लोका सविकासं समासते दशमन्दसविधः प्राणसेन्द्रियार्थेन्द्रियस्त्रिवित्वैरतो यतो वर्णस्तद्विभूतिर्वदस्वनः यत्र पुत्रेश पौत्रेश नप्तृभिः गोत्रजै प्रजाभिचित्राकृतयः आसन् या भृतं ततं प्रजापतीनां सपतिश्चक्लुते कान् प्रजापतीन् सर्गास्येवान् सर्गाश्च मनोन्वन्वन्तराधिपान् एतेषामपि वंशाश्च वंशानुचरितानि च उपर्यतश्च ये लोका भूमिर्मित्रात्मजा सते तेषां संस्थां प्रमाणं च भूलोकस्य च वर्णय त्रियं मानुषदेवानां सरीसृपतपुत्राणां वदन सर्गसंव्यूहं गार्भस्वेदद्योद्भवां गुणावतारिर्विश्वस्य सर्गस्तत्यप्याश्रयं सृजत श्रीनिवासस्य व्याचक्षोदारविक्रमं वर्णाश्रमविभागाश्च रूपशीलस्वभावतदृषीणां जन्मकर्मादिवेदस्य च विकर्षणं यज्ञस्य च वदानानि योगस्य च पद प्रभो नैष्कर्म्यस्य साङ्ख्यस्य तन्त्रं वा भगवत्प्रश्नं पाखण्डपदवैषम्यं प्रतिलोमनिवेशनं जीवस्य गतव्याश्च यावतीर्गुणकर्मजा धर्मार्थकां मोक्षाणां निमित्यान्यविरोधतः वार्ताया दण्डनीतस्य सदस्यतविधिं पृथक् श्राद्धस्य च विधिं ब्रह्मन् पितॄणां सर्गमेव च ग्रहनक्षत्रताराणां कालावयव संसदिं दानस्य तपसो वापि यच्चिष्टापूर्तयो फलं प्रवासस्तस्यो धर्मो यस्य पुंसोतातदीयेन भगवांस्तस्य धर्मयोनिर्जनार्दनः सम्प्रसीदति वा येषामेतदाख्यैः चानघानुव्रतानां शिष्याणां पुत्राणां च द्विजोत्तम अनापृष्टमविब्रूयर्गुरुभो दीनवत्सलाः तत्त्वानां भगवंस्तेषां कतिधा प्रतिसङ्क्रमः तत्रेमं क उपासयन् कौ सुदनुसेरते पुरुषस्य च संसारं स्वरूपं वा परस्य च ज्ञानं च नैगमं यत्तद्गुरुशस्य प्रयोजनं निमित्तानि च तस्य प्रोक्तानि न कसूरिभिः स्वतो ज्ञानं कुतः पुंसा भक्तिर्वैराग्यमेव वा एतान् मे पृच्छतः प्रश्नान् हरे कर्म विवित्स्या ब्रूहि मेज्ञस्य मित्रात्वादजया नष्टचक्षसा सर्वे वेदाश्च यज्ञाश्च तपोदानानि चानघा जीवा भयप्रदानश्च न कुर्वीरनुकुलापि श्रीशुकवाच स इत्थमा पृष्ठपुराणकल्पकुरु प्रधानेन मुनिप्रधान प्रवृद्धर्ष भगवत्कथायां सञ्चोदितस्तं प्रसन्निवाह श्रीमद्भागवते महापुराणे पारं संहितायां तृतीयस्कन्धे सप्तमोऽध्यायः श्रीराधाकृष्णचरणार्पणमस्तु कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः अवतारो हरिर्योऽयं कीर्तयेदन्वहं नरः सङ्कल्पास्तस्य सिद्ध्यन्ति स याति परमां गतिम् ॐ नमो भगवते वासुदेवाय अष्टमोऽध्याय मैत्रेयवाच सत्सेवनीयो वदपूर्वं स्वयल्लोकपालो भगवत्प्रधान बहुविधेहा जतकीर्तिमालां पदे पदे नूतनयस्य वीक्षणं सोऽहं नृणां छल्लसुखाय दुःखं महद्गतानां विरमाय तस्य प्रवर्तये भागवतं पुराणं यदा साक्षात् भगवान् ऋषभ्यासीनमुर्व्यां भगवन्तमाद्यं सङ्कर्षणं देवमकुण्ठसत्त्वं विवित्सवस्तत्त्वमतः परस्य कुमारमुख्या मुनयो न पृच्छन् स्वमेव दर्शनं बहुमानयन्तं यं वासुदेवा विधवानन्ति प्रत्यग्धताक्षां मुजकोशमीश तन्मीलयन्तं विबुधोदयाय स्वर्धन्यदाद्रे स्वजटाकलापे प्रभस्पृशन्तश्चरणोपधावन् पद्मं यदर्जन्त्य राजकन्या सप्रेमनाना बलिभिर्वरार्था मुहुर्गणन्तो वचसानुरागस्खलत्पदेन शगतानि तज्जाः किरीटसाहस्रमणिप्रभेकर्पद्योतिताद्दामफणसहस्रं प्रोक्तकलेतद्भगवत्वमेन निवृत्तधर्माभृताय तेन सनत्कुमाराय स चापृष्ट साङ्ख्यानायाङ्गधतभृताय साङ्ख्याय न पारमहंसमुख्यो विवक्षमाणो भगवद्विभूति जगत्सुरो जगत्सोऽस्मद्गुरुवे नुताय पराशरायात बृहस्पतिश्च प्रोवाच मह्यं च दयालुरक्तो मुनिपुलस्तेन प्राणमाद्यं सोऽह्यं तत्त्वैव कथयामि वत्स श्रद्धालवनित्यमनुव्रताय उदाप्लुतं विश्वमिदं तदासीद् यन्निद्रयामीलितदृङ्नमीलयत् अहीन्द्रतल्पे दिशयानेकः कृतक्षणः स्वात्मरतौ निरीह स्वन्तश्रीतिर्वितभूतसुष्मकालात्मकां शक्तिमुदीरयाण उवास तस्मिन् शैले पदे स्वेयथानलोदारुनिरुद्धवीर्यचतुर्युगानां च सहस्रमप्सु स्वपंसयोधीरितया स्वशक्त्या कालाख्या साधितकर्मतन्त्रो लोकानपीनान्ददशे स्वदेहे तस्यार्थसूक्ष्माभिनिविष्टचित्ते रतन्तर्गतोऽर्थो यरसातनीयान् गुणेन कालानुगतेन बद्धः स्वशस्तदा विद्यतना विदेशात्
सपद्मकोशो सहसोदतिष्ठन् कालेन कर्म प्रतिबोधमेन स्वरोचसा तत्सैलं विशालं विद्योतयन्नर्कैवात्मयोनि तल्लोकपद्मं स एव विष्णो प्रावीशत्सर्वगुणावभासं तस्मिन् स्वयं वेदमयो विधाता स्वयं भवं यं स्म वदन्ति सोऽभूत् तस्यां स चाम्बुरकर्णिकायामवस्थितो लोकमपश्यमान परिक्रमन् व्योम्न विवत्रनेत्रश्चत्वारि लेभेनुदशं मुखानि तस्माद्युगान्तश्वसनावघूर्णं जलोर्मचक्रा सलिलाद्विमूढमुपाश्रित कञ्चमलोकतत्त्वं नात्मानमद्भावददातु देवैकायशेषो क एष यो सावहमब्जपृष्ठ एतत्कुतो वाब्जमनन्यदप्सु आस्ति यदस्ताधिकञ्चनेतदधिष्ठितं यत्र सदानुभाव्यं सत्यमद्वीक्ष तदाब्जनालनोडिर्बृन्दजलमाविवेश नार्वागतस्थ नार्वागतत्स्खलनारनालमाभिं विचित्वन्स्तविदन्दजातः तमस्य पारे विदुरात्मसर्गं विचिन्वतो भूतमहाश्रणोभिः यो देहवाजां भयमीरमाणः पारेक्षणोत्यायरजस्वी हेतिः ततो निवृत्त्योपतिलब्धकामः स्वदिष्णमासाद्य पुनः सदैव सनिर्जतश्वासनिवृत्तचत्यनशेततारूढसमाधियोगः कालेन सौजपुरुषाय सापि प्रवृत्तियोगेन विरूढबोधः स्वयं तदन्तर्हृदे विभातमपश्यता पश्यति यन्नपूर्वं मृणालकोरायतशेषभोगपर्यङ्कैकं पुरुषं शयानं फणादपत्रयुतमूर्धरत्नं द्युविरतध्वान्तयोगान्ततो ये प्रेक्षां क्षपन्तं हरितोपलाद्रे सन्ध्याभ्रनीर्वेरुरुक्मूर्ध्न रत्नोदधारोष अधिसोमनस्य वनस्त्रजो वेणुभुजाङ्घ्रिपङ्घ्रे आयामतो विस्तृतस्वमान देहेन लोकत्रयसङ्ग्रहेण विचित्रदिव्याभरणांशुकानां कृतश्रियापाश्रितवेशदेहं पुंसां स्वकामाय विविक्तमार्गैरभ्यर्चतां कामददाङ्घ्रिपद्मां प्रदर्शयन्तः कृपयं नखेन्दुमयूखभिन्नङ्गुलिचारुपत्रं मुखेन लोकार्तिहरस्मतेन परिस्फुरत्कुण्डलमण्डितेन शोणायतेनाधरबिम्बवासवृत्तिरयन्तं सुनसेन शुभ्रा कदम्बकिञ्जल्कविषङ्गवाससा सुलङ्कृतं मेखलयानतं विहारेण चानन्दधनेन वत्स श्रीवत्सवक्षस्थलवल्लभेन परार्धकैयूरमणिप्रवेकपर्यस्त्रदोदण्डसहस्रशाकम् अव्यक्तमूलं भुवनाङ्घ्रिपेन्द्र महेन्द्रभोगैरधिवीतवल्शं चराचरौको महेन्द्रबन्धं सलिलोपगूढं किरीटसहस्रहिण्यशृङ्गम् आविर्भवत्कौस्तुभरत्नगर्भं निवीतमाम्नायमधुव्रतश्रिया स्वकीर्तिमय्या वनमालया हरिं सूर्यन्दवाय ज्ञपुत्रदाभि परिक्रमात् प्राधनिकैदुरासदम् तर्हि तन्नाभिसरसरोजमात्मानमम्ब स्वचनं वियच्छ तदर्शदेवो जगतो विधाता नातः परं लोकविसर्गदृष्टिः सकर्मबीजं रजसोपरक्तः प्रजाशिक्षन्यदेव दृष्ट्वा अस्तोद्विसर्गाभिमुखस्तमीड्यम् अव्यक्तवर्त्मन्यविवेशितात्मा जय श्रीमद्भागवते महापुराणे पारमहंससंहितायां तृतीयस्कन्धष्टमोऽध्यायः श्रीराधाकृष्णचरणार्पणमस्तु। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। अवतारो हरेर्योऽयं कीर्तयेदन्वहं नरः संकल्पास्तस्य सिद्ध्यन्ति स याति परमां गतिम्।